राधेति विशाखा नक्षत्रम्, अनुराधा इति नक्षत्रम् अस्ति। राधा नक्षत्रम् इत्युक्ते विशाखा। तर्हि राधा च अनुराधाश्च राधानुराधाः इति। राधा च अनुराधाः च, अनुराधा इति ग्रूप् अस्ति, अर्थात् तत्र अनुराधा नक्षत्रगणः अस्ति, एकनक्षत्रं नास्ति। तर्हि राधा च अनुराधाश्च राधानुराधाः तद्युक्ता रात्रि इत्यर्थः। तद्युक्ता रात्रि, तद्युक्ता रात्रि। प्रक्रियां पश्यतु। राधानुराधा इति शब्दः, राधानुराधा इति शब्दः, तस्मात् छ प्रत्ययः। राधानुराधा इति शब्दः, तस्मात् छ प्रत्ययः। ई आदेशः, ई आदेशे राधानुराधा ईय, राधानुराधा ईय यस्य दिशा इति इकारलोपः। राधानुराधीय, राधानुराधीय टाप् प्रत्ययः, राधानुराधीया इति, रात्रि इति स्त्रीलिङ्गशब्दः, तेन राधानुराधीय इति। राधानुराधीय इति भवति। तर्हि अग्रे पश्यामः। इदानीं राधानुराधीया रात्रिः इति प्रयोगः, अर्थात् राधा नक्षत्रेण इत्युक्ते विशाखा नक्षत्रेण अनुराधीया नक्षत्रैः च युक्ता रात्रि इत्यर्थः। तर्हि अत्रापि किं नास्ति, तत्र विशेषे अविशेषे च इति अस्ति, उभयमपि अस्ति। अग्रे गच्छामः। दृष्टं साम, भिन्न भिन्न शब्दाः भवन्ति भो, अत्र नक्षत्रविषयः समाप्तः। इदानीं किञ्चित् अग्रे गच्छति। अत्र बहु पूर्वप्रकरणमिव नास्ति। पूर्वप्रकरणे अपत्याधिकारं, सर्वत्र अपत्यम् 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 इति चलति, अत्र तथा नास्ति। वयं कुतः तेन रक्तं रागाद् अभवत्, पुनः इदानीं तेन युक्त नक्षत्रवाचक, इदानीं भिन्नम् आगतं। दृष्टं साम, दृष्टं साम इति। दृष्टं साम इत्युक्ते किम् अस्ति? दृष्टं साम तेन इत्येवेति अनुवर्तते एव इत्यर्थः। तेन दृष्टं साम इत्यर्थे तृतीयान्ताद् अणादयः स्युः इत्यर्थः। तत्र पश्यतु, तेन दृष्टं, केनापि ऋषिणा दृष्टं साम, केनापि ऋषिणा दृष्टं साम, तत्रापि अनुवृत्तिः अस्ति। तेन, तेन तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। तेन इति अनुवृत्ति, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अधिकारः, अधिकारः तृतीयान्तादित्यर्थः। तर्हि सूत्रस्य अर्थः किमस्ति? तेन रक्तं रागादिति सूत्रात् तेन इति अनुवृत्ति, प्रमुखानुवृत्ति एषः एक एव अस्ति। तृतीयान्त समर्थशब्दात् सामवेदं दृष्टवान् इत्यर्थे, सामवेदं दृष्टवान्, दृष्टं साम, सामवेदं दृष्टवान् अर्थात् तेन ऋषिणा किं कृतवान्?
दृष्टवान् सः साक्षात्कारं कृतवान् किं साममन्त्रस्य सामवेदस्य ऋचा तस्य एतत् कृतवान् इति तर्हि तस्मिन् अर्थे किं भवति तस्मात् किं भवति तस्मात् अण् प्रत्ययः भवति यः ऋषिः साम दृष्टवान् तस्मात् किं भवति तस्मात् शब्दात् ऋषिवाचकात् शब्दात् अण् प्रत्ययः भवति तत्रैव पश्यतु दृष्टं साम इत्यर्थे यः अण् सः वा इत्यर्थः तत्र एवमपि अस्ति अर्थे वार्तिकमपि अस्ति तत्र किमस्ति अस्मिन् अर्थे अण् डित् वा इति अस्मिन् अर्थे अण् डित् वा इति वदति सः इत्युक्ते तस्य किञ्चित् डित्वम् आरोपयति दृष्टार्थे यः अण् भवति तद् विकल्पेन डित् भवति किं वदति तस्य अतिदेशः अस्ति डित्वम् अतिदिशति अर्थात् तत्र डित्वम् आरोपयति कुत्रचित् अस्ति खलु एतादृशम् एतत् सूत्रम् एवं चिन्त्य वस्तुतः डकारः इत् नास्ति अस्मिन् अण् मध्ये परन्तु तत्र किं करोति डित्वम् अतिदेशः भवति वार्तिकम् अतिदिशति तत्र किं डित्वम् अर्थात् डित् इति वा तत् करणीयमिति डित् करोति चेत् तत्र भेदः भवति अग्रे तद् अग्रे वदामि अहं प्रथमं तु एतत् पश्यामः वसिष्ठेन दृष्टं साम वसिष्ठेन दृष्टं साम इत्युक्ते वसिष्ठेन दृष्टं साम इत्युक्ते सामवेदस्य कश्चन मन्त्रः भागः वसिष्ठ ऋषिणा साक्षात्कृतः इत्यर्थः वसिष्ठेन ऋषिणा साक्षात्कृतः कश्चन सामवेदस्य भागः साममन्त्राः इति वासिष्ठम् इति प्रयोगः वासिष्ठं साम इति तर्हि मूलशब्दः वसिष्ठशब्दः वसिष्ठशब्दात् किं भवति वसिष्ठशब्दात् अण् प्रत्ययः वसिष्ठशब्दात् अण् प्रत्ययः अण् प्रत्ययः भवति चेत् वसिष्ठ आ नकारस्य लोपे नकारस्य संज्ञालोपः आदिवृद्धि वासिष्ठ आ आदिवृद्धि वासिष्ठ आ यस्य इति च इति अकारलोपः वासिष्ठ आ वासिष्ठ सुप्रत्यये अमादेशे पूर्वरूपे वासिष्ठम् इति रूपं भवति वासिष्ठम् इति रूपम् तदनन्तरं वार्तिकम् अस्मिन् अर्थे अण् डित् वा वक्तव्यः इति अस्मिन् अर्थे अण् डित् वा वक्तव्यः अर्थात् दृष्टं साम दृष्टम् इत्यर्थे अण् प्रत्ययस्य यः अण् प्रत्ययः विहितः तस्य किं भवति विकल्पेन डित्वं वदति डित्वम् अतिदेशः तद्वत् डित्ववत् करोति विकल्पेन करोति तर्हि तेन किं भवति डित् भवति चेत् यानि यानि कार्याणि भवन्ति ये विधयाः भवन्ति ते भवन्ति इत्यर्थः तेन किं यदा उदाहरणाय तत्र अस्ति उशनसा दृष्टं रूपद्वयम् औशनम् इत्यपि रूपमस्ति औशनसम् इत्यपि रूपमस्ति औशनम् उशनसा दृष्टं साम उशनसो नाम ऋषिः उशनस् इति उशनस् कः अस्ति शुक्राचार्यः उशनस् इत्युक्ते कः अस्ति शुक्राचार्यस्य अपरनाम पर्यायशब्दः अस्ति शुक्राचार्य तर्हि शुक्राचार्येण इति तत्र उशनसा किं भवति
उशनसा दृष्टं साम इत्यर्थे उशनस् इति शब्दात् अण् प्रत्ययः अनेन सूत्रेण दृष्टं साम इति सूत्रेण अण् प्रत्ययः आदिवृद्धि औशनस् द्वित्वमस्ति चेत् किं भवति यदि अनेन वार्तिकेन अस्मिन् अर्थे अण् डित् वा वक्तव्यः इति सूत्रेण अत्र विकल्पेन डिद्वद्भावः विकल्पेन डिद्वद्भावः यदि डिद्वद्भावः भवति चेत् किं भवति तत्र टेः इति सूत्रेण टिलोपः भवति टेः इति सूत्रेण डित्वसामर्थ्यात् टेः डित्वसामर्थ्यात् तत्र किं भवति टेः इति सूत्रम् टेः इति सूत्रेण किं भवति टिलोपः तर्हि औशनस् इत्यस्य अस् इति अन्तिम टि भागः लुप्यते अवशिष्यते औशन औशन अ औशन औशन अ औशन सुप्रत्यये प्रातिपदिकम् नपुंसकलिङ्गं सुप्रत्यये अमादेशे पूर्वरूप एकादेशे औशनम् इति रूपं सिद्ध्यति औशनम् इति एकं रूपम् अपरं रूपं नाम औशनसम् इति रूपं भवति औशनसम् उशनस् अ आदिवृद्धि औशनस् अ औशनस प्रातिपदिकं सुप्रत्यये ऋत्वविसर्गे सॉरी क्षम्यताम् अमादेशे पूर्वरूपे औशनसं दृष्टं साम अस्ति खलु नपुंसकलिङ्गम् औशनसम् इति रूपं प्राप्नोति इति रूपद्वयं दृष्टं साम अग्रिमं सूत्रं कलेर्ढक् कलेर्ढक् ठक् प्रत्ययः विधीयते ठक् प्रत्ययः विधीयते अत्र कलिना दृष्टम् इति कलि इति ऋषि तेन ऋषिणा दृष्टं साम इत्यर्थे कालेयं साम इत्युच्यते कालेयं साम कालेयं साम तत्र किं किमस्ति तेन इति अनुवर्तते तेन युक्तं तेन रक्तं रागादिति सूत्रात् दृष्टं साम इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च अधिकारः सूत्रार्थः सूत्रार्थः स्पष्टः इति कृत्वा कुत्रापि न दत्तम् इत्युक्ते तृतीयान्त समर्थात् कलिशब्दात् दृष्टं साम इत्यर्थे ठक् प्रत्ययः स्यात् इति सूत्रार्थः किं भवति तृतीयान्तात् समर्थात् कलिशब्दात् तृतीयान्तात् समर्थात् कलिशब्दात् दृष्टं साम इत्यर्थे ठक् प्रत्ययः स्यात् ठक् प्रत्ययः स्यात् कित् अस्ति कित् अस्ति कित् अस्ति इति कृत्वा आदिवृद्धि एतस्य सूत्रस्य विषये अस्तु प्रक्रियां पश्यामः प्रक्रिया अस्ति कलि इति शब्दः कलिना दृष्टं
कलिना दृष्टम् इति। कलिना दृष्टं साम, कलिना दृष्टं साम इत्यर्थे कलिना दृष्टं साम इत्यर्थे कलि शब्दात् अनेन सूत्रेण ठक् प्रत्ययः ठकारस्य संज्ञालोपः कलि ध अयनेयीनीय सूत्रेण एय आदेशः कलि एय, कलि एय, कलि एय आदिवृद्धि कालि एय यस्य दिच इति इकारलोपः काल एय कालेय साम नपुंसकलिङ्गं तेन कारणेन सुप्रत्यये अमादेशे पूर्वरूपे कालेयम् इति रूपं, कालेयम् इति रूपम्। महाभाष्ये महाभाष्ये एतत् सूत्रं पृथक् दत्तं नास्ति, पृथक् नास्ति, महाभाष्ये नास्ति। तत्र दृष्टं साम इति सूत्रेण सह वार्तिकरूपेण तत्र दत्तमस्ति। दृष्टं साम कलेर्ठक् इति, दृष्टं साम कलेर्ठक् इति महाभाष्ये एतद् वार्तिकरूपेण दत्तमस्ति। दृष्टं साम कलेर्ठक् इति। प्राग्दिव्यदीयेषु अर्थेषु अग्निशब्दात् कलिशब्दात् च ठक् प्रत्ययस्य विधानं भवति इत्यपि दृश्यते। सर्वत्र अग्निकलिभ्यां ठक् इति, सर्वत्र अग्निकलिभ्यां ठक् इत्यपि दृश्यते। बालमनोरमाकारः मौनं करोति, बालमनोरमाकारः किमपि न वदति। पश्यतु कलेर्ढक् कथं, तत्र किमपि नास्ति, विवरणं नास्ति। नागेशस्य मतं, नागेशभट्टः शेखरकारः, नागेशभट्टस्य मतमस्ति कलेर्ढक् इति वक्तव्यम् इति वार्तिकमस्ति। कलेर्ढक् इति वक्तव्यम् इति वार्तिकमस्ति नागेशभट्टस्य मतं। तर्हि अस्मिन् सूत्रे वादविवादः अस्ति। भाष्यकारस्य मतं भिन्नं, सूत्रकारः कलेर्ढक् इति भिन्नं दृश्यते। मनोरमाकारः मौनं भजति, अनन्तरं शेखरकारः तु कलेर्ढक् इति वक्तव्यम् इति वार्तिकं वदति। इति अस्मिन् विषये भिन्न भिन्न अभिप्रायाः सन्ति इत्यर्थः। इति एक सामान्य विवरणं। वामदेवाड्यड्यौ इति सूत्रं किमस्ति? वामदेवाड्यड्यौ, वामदेवाड्यड्यौ प्रत्ययद्वयं। डड्यौ इति किमस्ति? डड्यौ इत्युक्ते प्रत्ययद्वयं। वामदेवात् द्यत् द्यौ, द्यड्यौ प्रत्ययद्वयं। किं किं? द्यत् द्य इति द्यड्यौ। द्यत् प्रत्ययः अपि भवति, द्यप् प्रत्ययः अपि भवति। कस्मात् शब्दात्? वामदेव इति शब्दात्। वामदेवो नाम ऋषि, वामदेवो नाम ऋषिः। वामदेवेन दृष्टं साम वामदेव्यं। तत्र डकारस्य इत्संज्ञालोपः, तकारस्यापि इत्संज्ञालोपः, तर्हि या इति अवशिष्यते। उभयत्रापि या इति अवशिष्यते। द्यत्तपि भवतु द्यापि भवतु, य इत्येव अवशिष्यते। वामदेव य इति अवशिष्यते। तत्र स्वरनिमित्तम् अस्ति। तत् स्वरनिमित्तं त इत् कृतम्।
तकारः इत् भवति चेत् स्वरविशेषः तस्मिन् विषये वदामः तस्मिन् विषये अनन्तरं वदामि प्रथमं वामदे तत्र अस्ति तेन दृष्टं साम इत्यादि अनुवृत्तिः सर्वं भवति सूत्रार्थः तु एवमेव भवति तृतीयान्त वामदेव शब्दात् दृष्टं साम इत्यर्थे द्यत् अनन्तरं ड्य इति प्रत्ययद्वयं स्यात् इत्यर्थः स्पष्टमस्ति सूत्रार्थः स्पष्टः वामदेव शब्दात् दृष्टं साम इत्यर्थे द्यत् ड्य इति प्रत्ययद्वयं स्यात् वामदेव शब्दात् य वामदेव य यस्य इति च इति अकारलोपः वामदेव य वामदेव्य वामदेवेन दृष्टं साम वामदेव्यं वामदेव्यं वामदेवया वामदेव्य सुप्रत्यये अमादेशे पूर्वरूपे वामदेव्यम् इति अस्ति अस्मिन् विषये किञ्चित् विवरणं करणीयमस्ति वामदेव शब्दात् यः प्रत्ययः भूत्वा वामदेव्यम् इति शब्दः भवति इति उक्तम् तर्हि तत्र अहं पश्यामि इदानीं केवलं य इति प्रत्ययः विधीयते य इति प्रत्ययः विधीयते वामदेव शब्दात् ड्या ड्यत् विना य इति विधीयते चेदपि वामदेव्यम् इति रूपं तु प्राप्नोति एव ड्यत् ड्या इत्यस्य आवश्यकता नास्ति तर्हि तस्मिन् विषये चर्चा अस्ति तद् वयम् अग्रिमे वर्गे पश्यामः